श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनाम् उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणाम् ब्रह्मणस्पत आनशृण्वन्नोतिभिः सेदसाधनम् प्रणो देवी सरस्वती वाचेभिर्वाजिनीपते धीनामभित्रयवतो गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ भ्रातरग्निं भ्रातरिन्द्रकं हवामहे भ्रातर्मित्रावरुणः भ्रातरश्विनः भ्रातर्जितं भूषणं ब्रह्मणस्पतिं भ्रातः सोममुदरुद्रकं हुवेम भ्रातर्जितभगमुग्रकं हुवेम वयं पुत्रमतिथेर्ह्यो विदर्थात् आर्द्रश्चिद्ध्यं मन्यमानस्तुरश्चित् राजासिद्ध्यं भगं भक्षेभ्यः भगः प्रणयधर्मगः सत्यराजः भगेमान् धियमुदभदन्नः भगः प्रणो जनयगो विरश्मैः भगः प्ररवर्वन्तः स्यामः उदयराणीं भगवन्तः स्यामः उदप्रबद्धोदमध्येन्ना उदोदिता भगवन् सूर्यश्च वयं देवानागं सुमतौ श्यामः भग एव भगवागमस्तु देवाः येन वयं भगवन्तः स्यामः तं तावः सर्वहित्यो हवीमे रणो भगपुरयेतावभेह समत्फला योषसोरमन्था तदिग्रामे वसुचये पदाय अर्वाचीर्णं वसुमिदं वहन्नः रसमिवाश्वावाजिनः वहन्तुरश्वावतेर्कौमतेर्नौशासः वीरमतेर्सदमुच्छन्तु भद्राः ऋतं दुहानागं विश्वसप्रवीणाः यूयं पादस्वस्तिभिः सदा नः योऽग्नेर्भागीरकं सन्तमता भागं सुकीर्षति अभागमग्नेतं कुरु मामग्नेर्भागिनं कुरु। योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुवान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति एवं भेदा योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्निरायतनं वेद आयतनवान् भवति आपो वाग्निरायतनम् आयतनवान् भवति एवं भेदा योपामायतनं वेद आयतनवान् भवति अग्निर्वापामायतनम् आयतनवान् भवति योऽग्निरायतनं वेद आयतनवान् भवति आपो वा अग्निरायतनम् आयतनवान् भवति एवं भेदा योपामायतनं वेद आयतनवान् भवति वायुर्वापामायतनम् आयतनवान् भवति यो भायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेदा योपामायतनं वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति योमुष्यतपदायतनं वेद आयतनवान् भवति आपो वा अमुष्यतपदायतनम् आयतनवान् भवति एवं भेदा योपामायतनं वेद आयतनवान् भवति चन्द्रमा वापामायतनम् आयतनवान् भवति यश्चन्द्रमदायतनं वेद आयतनवान् भवति आपो वै चन्द्रमदायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति
నక్షత్రాణి వా అపామాయతనం ఆయతనవాన్ భవతి యో నక్షత్రాణామాయతనం వేద ఆయతనవాన్ భవతి ఆపో వై నక్షత్రాణామాయతనం ఆయతనవాన్ భవతి ఏవం భేద యోపామాయతనం వేద ఆయతనవాన్ భవతి పర్జన్యో వాపామాయతనం ఆయతనవాన్ భవతి యః పర్జన్యస్యాయతనం వేద ఆయతనవాన్ భవతి ఆపో వై పర్జన్యస్యాయతనం ఆయతనవాన్ భవతి ఏవం భేద యోపామాయతనం వేద ఆయతనవాన్ భవతి సంవత్సరో వాపామాయతనం ఆయతనవాన్ భవతి యత్సంవత్సరస్యాయతనం వేద ఆయతనవాన్ భవతి ఆపో వై సంవత్సరస్యాయతనం ఆయతనవాన్ భవతి ఏవం వేద యోऽप्सुनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठति राजाधिराजाय प्रसीयताहिने नमो वयं वै श्रवणाय कुर्महे तमे कामान् कामकामाय पश्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानसो हरेण नाखं निहितं गुहायां बिभ्राजतेन हृदयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थात् संन्यासयोगात् हृदयः शुद्धसत्त्वाः हे ब्रह्मलोके धूपरान्तकाले हरामृतात् परिमुच्यन्ते सर्वे अह्रं विभापं परमेश्वभूतं यत्पुण्डरीकं पुरमध्यसघ्रस्थं तत्रापि दघ्रं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यं यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ओम् गणेशशरणं परमपावनं सत्यसायिनं गजाननं गणेशशरणं परमपावनं सत्यसायिनं गजाननं गणेशशरणं परमपावनं सत्यसायिनं गजाननं
साहिनं गजाननम् गिरिडि महादेवा देवा गिरिडि महादेवा दुर्गा लक्ष्मी सरस्वती साई भवानी माँ दुर्गा लक्ष्मी सरस्वती साई भवानी
सरस्वती साई भवानी माँ
सब मिल बोलो ओम नमः शिवाय बोलो बोलो सब मिल बोलो ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय बोलो बोलो सब मिल बोलो ओम नमः शिवाय